ह्रीं सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। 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 ह्रीं सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी। एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरे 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 एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरे। एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधाप्रशमनं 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 त्रैलोक्यस्याखिलेश्वरे। एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्। ह्रीं सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरे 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 एवमेव त्वया कार्या मस्मद्वैरे विनाशनम्।